प्रधानमंत्री नरेंद्र मोदी यास् चक्रवात प्रभावस्य समीक्षायै अद्य ओडिशाम् अथ च पश्चिमबंगालं गमिष्यति। असौ प्रभावितक्षेत्राणां वायवीय सर्वेक्षणं करिष्यति। तत्रैव प्रधानमंत्री समीक्षोपवेशनम् अपि करिष्यति। नीति आयोगस्य सदस्यः डॉक्टर वी.के. पॉल सूच्यौषधीकरण कार्यक्रमे प्राह यत् फाइजर पक्षतः औषधस्य उपलब्धतायै लब्धसंकेतैः एव सर्वकारः निर्माणी च आयाताय मिलित्वा कार्यं कुरुतः। भारते कोविड मृत्युमितौ निराधार तथ्यानां नास्ति कोऽपि वैज्ञानिकाधारः। कोरोना संक्रमण कारणेन 67 दिवंगत पत्रकाराणां परिजनेभ्यः केन्द्र सर्वकारः वित्तीय सहयोगं विधास्यति। सूचना प्रसारण मन्त्रालयः पत्रकार कल्याण योजनान्तर्गतं प्रत्येकं परिवाराय दास्यति 5 लाख रूप्यकात्मक सहायता राशि। देशे सूच्यौषधीकरणस्य कार्यं जवीयस्य गत्या वर्धते। दत्ताः 20,54,50,00,000 सूच्यौषधमात्राः 45तः अधोवर्षीयेभ्यः अधुना पर्यन्तं 1,50 कोटितोप्यधिकमात्राः दत्ताः। विदेश मंत्री एस जयशंकरः अमेरिकायाः राष्ट्रीय सुरक्षा परामर्शक जैक सुलिवन अथ च बाइडेन प्रशासनस्य वरिष्ठाधिकारिभिः मिलितवान्। कोविड महामारी, हिंद प्रशांत यात्रा इत्यादि विभिन्न अन्ताराष्ट्रिय द्विपक्षीय विषयेषु विहिता चर्चा। बशर अल असद चतुर्थवारं निर्वाचन जयान्ते अग्रिम कार्यकालाय सीरियायाः राष्ट्रपति पदे स्थास्यति। विगत 10 वर्षेभ्यः हिंसावृत्ते देशे बशर अल असद आगामी 7 वर्षेभ्यः स्थास्यति राष्ट्रपतिः। अभिवादये, अहमस्मि हेमलता। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणेऽस्मिन्। अथ वार्ताः विस्तृतीकृताः। प्रधानमंत्री नरेंद्र मोदी यास् चक्रवात प्रभावस्य समीक्षायै अद्य ओडिशाम् अथ पश्चिम बंगालं गमिष्यति। असौ बालासोर, भद्रक, पूर्व मेदिनीपुर सदृश प्रभावित क्षेत्राणां वायवीय सर्वेक्षणं करिष्यति। तत्रैव भुवनेश्वर, पश्चिम बंगालस्य पश्चिम मेदिनीपुर जनपदस्य केकलाई कुंडायां च समीक्षोपवेशनं करिष्यति। पश्चिम बंगालस्य मुख्यमंत्री ममता बनर्जी प्रधानमंत्री द्वारा आहूत समीक्षोपवेशने आगमिष्यति। मुख्यमंत्री कथितवान् यत् प्रधानमंत्री राज्ये चक्रवात कारणात् जातहानि संदर्भे चर्चायै उपवेशने आहूतवान् अस्ति। तस्मिन् अहमपि भविष्यामि। प्रारंभिक समीक्षायां राज्य सर्वकारेण अल्पात् अल्पं 15,000 कोटि रूप्यकाणां हानेः आकलनं कृतमस्ति। केन्द्र सर्वकारेण 400 कोटि रूप्यकाणाम् अग्रिम सहयोगरूपेण दानस्य घोषणा विहिता अस्ति। किन्तु राज्य सर्वकारस्य पक्षतः मुख्यमंत्री आह यत् 1,000 कोटि रूप्यकाणि अन्यद् आवंटितानि स्युः। नीति आयोगस्य सदस्यः डॉक्टर वी.के. पॉल सूच्यौषधीकरण कार्यक्रमे प्राह यत् फाइजर पक्षतः औषधस्य उपलब्धतायै लब्धसंकेतैः एव सर्वकारः निर्माणी च आयाताय मिलित्वा कार्यं कुरुतः। भारते कोविड मृत्युमितौ निराधार तथ्यानां नास्ति कोऽपि वैज्ञानिकाधारः। Done ad hoc and without any basis. Distorted estimates कुछ लोगों ने बैठ के मोर्टेलिटी वाले पार्ट पे इन्फेक्शन के लिए सीरोलॉजी का हमारा ही डेटा इस्तेमाल किया है, वो भी जनवरी दिसंबर वाला। वेदर इट अप्लाइज टुडे वी डोंट नो। ऑन व्हाट बेसिस दिस ग्रुप पुल्स आउट इन्फेक्शन मोर्टेलिटी रेट ऑफ 0.3 एक सिनेरियो, 0.15 एक सिनेरियो, 0.6 एक सिनेरियो? क्यों, किस बेस पे? दैट इज अ फ्लॉ इन दिस। दिस इज जस्ट एन assumption and a feeling of some people, and therefore this is something which should have been not published, particularly in so-called prestigious publication.
देशस्य राज्येषु गमागमरोधस्य नियमानां कारणेन कोरोना रोगिणां संख्यासु न्यूनता आगच्छति। प्रतिदिनं 4 लक्षात् अधिकसंख्यासु न्यूनतां प्राप्य सम्प्रति संख्या 2 लाख अस्ति। दिल्ली, यूपी, महाराष्ट्र, हरियाणा समेत्य नैके राज्येषु कोरोना प्रकरणेषु न्यूनता आगता। सर्वकारपक्षतः कोरोना महामारीम् अपाकर्तुं प्रयासानां परिणामाः कोरोना प्रकरणेषु न्यूनता अस्ति। स्वास्थ्य मन्त्रालयेन स्पष्टीकृतं यत् शीघ्रमेव अधिकमात्रायां कोरोना सूच्यौषधम् उपलब्धं भविष्यति। अस्य उत्पादने सर्वकारः वृद्धिं करोति। कोरोना संक्रमण कारणेन 67 दिवंगत पत्रकाराणां परिजनेभ्यः केन्द्र सर्वकारः वित्तीय सहयोगं विधास्यति। सूचना प्रसारण मन्त्रालयस्य अमित खरे सचिवस्य अध्यक्षतायां पत्रकार कल्याण योजना समितेः सम्पन्ने समुपवेशने प्रत्येकं परिवाराय 5 लाख रूप्यकाणां प्रावधानं विहितम्। दिवंगत पत्रकाराणां परिजनेभ्यः शीघ्रमेव सहयोगो मिलेत् इत्यतोऽस्य कृते साप्ताहिक आधारे पत्रकार कल्याण योजना समितिः आवेदनविषये समुपवेशनम् आयोजयिष्यति। देशे कोरोना संक्रमणं विरुध्य सूच्यौषधीकरणस्य कार्यं जवीयस्या गत्या वर्धते। भारते अधुना पर्यन्तं 20,54,50,00,000 सूच्यौषधमात्राः प्रदत्ताः सन्ति। सूच्यौषधीकरणाभियानस्य 132 दिने 26,58,218 सूच्यौषधस्य मात्राः दत्ताः। तत्रैव पूर्णे देशे 18 चतुश्चत्वारिंशत् वर्षीयायुवर्गस्य 1,51,52,सहस्राधिकाः जनाः सूच्यौषधीकरणस्य प्रथममात्रां गृहीतवन्तः। प्रधानमन्त्री नरेन्द्र मोदी राष्ट्रियाङ्किक स्वास्थ्याभियानस्य कार्यविस्ताराय जवीयस्या गत्या पदक्षेपाः उत्थापनाय निर्देशम् अदात्। अभियानम् इदं बृहत् संख्यायां स्वास्थ्यसेवाः सुलभाः कारयत् जनजीवनं सरलं करिष्यति। अभियानस्य प्रगति समीक्षायै उच्चस्तरीय समुपवेशनस्य अध्यक्षतां कुर्वन् प्रधानमन्त्री आह यत् नागरिकेभ्यः नूतनाभिः विविधतापूर्ण सेवाभिः अभियानमिदम् आंकिक स्वास्थ्य प्रौद्योगिकी क्षेत्रे क्रान्तिं विधास्यति। विगतवर्षाद् प्रारब्धे अभियाने अस्मिन् अधुना पर्यन्तं प्रायः 11,90,000 स्वास्थ्य परिज्ञान पत्राणि सिद्धानि, अथ च 3,106 चिकित्सकानां 1,490 स्वास्थ्य केन्द्राणां पञ्जीकरणं कारितम्। जम्मू कश्मीरस्य अधमपुर क्षेत्रे रात्रौ एकस्यां निर्माण्यां भीषणः अग्निदाहोऽभूत्। अग्निदाहः एतावत् भीषणम् आसीत् यत् तस्य प्रशमनाय भारतीय वायुसेना आहूतः। अग्निशमनाभियानमिदानीमपि प्रवर्त्यते। वित्तमन्त्री निर्मला सीतारमणः अद्य नईदेहल्यां दृश्यश्रव्य तन्त्रमाध्यमेन जीएसटी अर्थात् वस्तु एवं सेवाकर परिषदस्य 43तम उपवेशनस्य अध्यक्षतां करिष्यति। वित्तराज्यमन्त्री अनुराग ठाकुरः अपि उपवेशने भागं ग्रहीष्यति। राज्यानां संघशासित प्रदेशानां वित्तमन्त्री केन्द्रराज्यानां च वरिष्ठ अधिकारिणः अपि उपवेशने उपस्थिताः भविष्यन्ति। अमेरिकायाः 5 दिवसीय यात्रायै गतः विदेशमन्त्री डॉक्टर एस जयशंकरः अमेरिकीयं राष्ट्रिय सुरक्षा परामर्शदं जेक सुलिवन इत्यमुम् अमिलत्। ससमेव असौ बाइडेन प्रशासनस्य अन्यैः वरिष्ठाधिकारिभिः समम् अपि मन्त्रणां कृतवान्। मेलनावधौ डॉक्टर एस जयशंकरेण हिंद प्रशांत क्षेत्रम् अवलम्ब्य विस्तृत चर्चा कृता। कोरोना महामार्याः नियमनाय साहाय्य विषये अमेरिका भारत व्यापार परिषदा अथ अमेरिकीय वैश्विक कार्यबलस्य सदस्यैः समं तेन व्यापकरूपेण चर्चा कृता। अन्ये चापि नैके विषयाः परिचर्चिताः।
विदेशमन्त्रिणा उक्तं यत् महामार्याः प्रतिसङ्घर्षे भारतस्य प्रयासेषु अमेरिकायाः समवायानां भारत अमेरिकीय व्यापार निवेश संवर्धनाय अमेरिकीय जगतः प्रतिबद्धता प्रशंसनीयास्ति। बशर अल असद चतुर्थवारं निर्वाचन जयान्ते अग्रिम कार्यकालाय सीरियायाः राष्ट्रपति पदे स्थास्यति। असद हफीज नाम्नः स्वपितुः स्थान राष्ट्रपति पदाय एकचतुर्थादपि अधिकशताब्दी पर्यन्तं शासनं कृतवान्। सीरियायाः विपक्षेण निर्वाचनं विश्वासघातत्वेन कथितं। सीरियायाम् एकदशकात् संघर्षः प्रवर्तमानः। गृहयुद्धे प्रायः 3,88,000 दिवंगताः। देशस्य बृहत् संख्या स्वगृहाणि परित्यक्त्वा बहिः गताः। प्रायः 60 च विदेशे शरणं गृहीतवन्तः। निर्वाचनं सर्वकार नियन्त्रित क्षेत्रेषु सीरियायाः च केषुचित् दूतावासेषु कारितम्। प्रधानमन्त्री नरेन्द्र मोदी यास चक्रवात प्रभावस्य समीक्षायै अद्य ओडिशाम् अथ च पश्चिमबंगालं गमिष्यति। असौ प्रभावित क्षेत्राणां वायवीय सर्वेक्षणं करिष्यति। तत्रैव प्रधानमन्त्री समीक्षोपवेशनम् अपि करिष्यति। नीति आयोगस्य सदस्यः डॉक्टर वीके पॉल सूच्यौषधीकरण कार्यक्रमे प्राह यत् फाइजर पक्षतः औषधस्य उपलब्धतायै लब्धसंकेतैः एव सर्वकारः निर्माणी च आयाताय मिलित्वा कार्यं कुरुतः। भारते कोविड मृत्युमितौ निराधार तथ्यानां नास्ति कोऽपि वैज्ञानिकाधारः। कोरोना संक्रमण कारणेन 67 दिवंगत पत्रकाराणां परिजनेभ्यः केन्द्र सर्वकारः वित्तीय सहयोगं विधास्यति। सूचना प्रसारण मन्त्रालयः पत्रकार कल्याण योजनान्तर्गतं प्रत्येकं परिवाराय दास्यति 5 लाख रूप्यकात्मक सहायता राशिः। देशे सूच्यौषधीकरणस्य कार्यं जवीयस्या गत्या वर्धते। दत्ताः 20,54,50,00,000 सूच्यौषधमात्राः 45तः अधोवर्षीयेभ्यः अधुना पर्यन्तं 1,50,00,000तोप्यधिका मात्राः दत्ताः। विदेशमन्त्री एस जयशंकरः अमेरिकायाः राष्ट्रीय सुरक्षा परामर्शक जैक सुलिवन अथ च बाइडेन प्रशासनस्य वरिष्ठ द्विपक्षीय विषयेषु विहिता चर्चा। बशर अल असद चतुर्थवारं निर्वाचन जयान्ते अग्रिम कार्यकालाय सीरियायाः राष्ट्रपति पदे स्थास्यति। विगत 10 वर्षेभ्यः हिंसावृत्ते देशे बशर अल असद आगामी 7 वर्षेभ्यः स्थास्यति राष्ट्रपतिः। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।